श्रीहनुमान्स्तोत्रम् अञ्जनागर्वसम्भुतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतन्तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालं अरुणोदयसम्भवं नमामि रामदूतन्तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकायपरायणं नमामि रामदूतन्तम् सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भुतं ईषणारहितं हरिं नमामि रामदुतन्तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरं उदारचरितं विभुं नमामि रामदुदन्तं सर्वकार्यार्थसिद्धये गुरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयु नमामि रामदुदन्तं सर्वकार्यार्थसिद्धये दीक्षा उपाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतां सर्वकार्यात् सिद्धये विकाराध्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूपं तं सर्वकार्यार्थसिद्धये रेत्यादिवर्णानम् उच्चारणविधायकं नमामि रामदूतं सर्वकार्यार्थसिद्धये एदमानशरीरन्तं राजमानमुखाकृतिनि नमामि रामदूतं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि तं सर्वकार्यार्थसिद्धये औषधाद्रि समा नीत समन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये